श्रीगुरुभ्यो नमः। तत्र ब्रूमः शाब्दमतेः गवादिव्यक्त्यवगाहित्वम् अवश्यं कारणप्रयोज्यम्। शाब्दबुद्धिः नाम विषयः भवद्भिः ज्ञातः एव। पूर्वं तत्र न च वाच्यमिति या शङ्का कृता सः सिद्धान्तः एव अस्ति। सिद्धान्तः एव इदानीमत्र निरूप्यते, सैव विषयः निरूप्यते। शाब्दमतेः गवादिव्यक्त्यवगाहित्वम् अवश्यं कारणप्रयोज्यं। शाब्दबुद्धौ गो भासते, गौः भासते, तादृशव्यक्त्यवगाहित्वं यदस्ति, व्यक्तेः अवगाहनं केन भवति इत्युक्तौ कारणप्रयुक्तत्वात्। तद्भासकं तत्र अस्ति इति कृत्वा सः विषयः तत्र भासते। अतः कारणप्रयोज्यं जन्यधीविषयतायाः तत्प्रयोज्यत्वनियमात्। एवञ्च किं जातं, जन्यधीः जन्यः शाब्दबोधः भवति। शाब्दबोधे गोत्वं भासते, गौः अपि भासते। यस्मात् गोः गोत्वस्य च भानं वर्तते, तद्भासकं कारणम् एव तत्र स्वीकर्तव्यं, प्रयोजकं किञ्चित् कारणं स्वीकर्तव्यं। तच्च कारणं यथा गोत्वं, गोत्वे शक्तिज्ञानं, तथा गवि अपि शक्तिज्ञानं तत्र कारणं भवति इत्ययं विषयः पूर्वमस्माभिः चिन्तितः एव। तदेव अत्र इदानीं निरूपितं। तत्र प्रतिबन्धिः दीयते। अन्यथा यदि कारणप्रयुक्तत्वं न स्वीक्रियेत, कारणेन विनापि बोधे फले किञ्चित् यदि भासेत, तर्हि पक्षधर्मिकसाध्याद्यवगाहितादेरपि प्रयोज्यता न स्यात्। अनुमितिसामान्यं प्रत्येव ज्ञानत्वादिना हेतुत्वस्य लाघवेन औचित्यात्। तत्र उच्यते पर्वतः वह्निमान् इत्यनुमितिः जायते। पर्वतः वह्निमान् इत्यनुमितिं प्रति किं कारणं? परामर्शः कारणं। पर्वते एव वह्निः कुतः गृह्यते? महानसे वह्निः कुतः न गृह्यते? वह्निधूमयोः व्याप्तिः तु वर्तते। धूमदर्शनेन पर्वते एव वह्निः कुतः गृह्यते? महानसे वा, चत्वरे वा, गोष्ठे वा, अन्यत्र क्वचित् वह्निः गृह्यताम् इति चेत् पक्षधर्मताज्ञानं तत्र नियामकम् इति उच्यते। यस्मात् हेतुमत्ता पर्वते गृहीता, हेतुमत्ताज्ञानं पर्वतविषयिणी विषयकं, तस्मात् पर्वते एव तत्र वह्निः सिद्ध्यति। अतः पर्वतविशेष्यकत्वसम्पादनार्थं तत्र किं कृतं? पर्वतनिष्ठविषयतायाः प्रयोजकं किं भवति? पक्षधर्मताज्ञानम्। अतः तादृशपक्षधर्मताज्ञानसहकृतपरामर्शः पर्वते वह्निभासकः। पक्षधर्मताज्ञानसहकृतपरामर्शः पर्वते वह्निभासकः इति स्वीक्रियते। तत्रापि एवमेव अस्तु। यथा अत्र गोविशेष्यकगोत्वप्रकारकशक्तिज्ञानेन विनापि केवलगोत्वे शक्तिं गृहीत्वापि यथा गोविशेष्यकगोप्रकारकबोधः जायते, तद्वदेव अस्मिन् स्थलेपि पक्षधर्मताज्ञानम् अथवा परामर्शः इति किञ्चित् कारणं मास्तु एव। किं तत्र कारणं? ज्ञानं कारणम्। अनुमितिः यदि जननीया, अनुमितिं प्रति किं कारणं? ज्ञानं कारणं। ज्ञानत्वेन रूपेण ज्ञानं कारणम् इति स्यात्। बहुलाघवमस्ति, लाघवमेव खलु भवताम् अपेक्षते, तर्हि बहुलाघवमस्ति। ज्ञानत्वेन रूपेण ज्ञानं कारणम् अनुमितिं प्रति इति क्रियते चेत् पर्वते एव वह्निः सिद्ध्येदिति तत्र नियमः न स्यात्। यदि पर्वते एव यदि वह्निसिद्धिः अपेक्षिता, तर्हि पूर्वं पर्वते एव धूमवत्ताज्ञानं तत्र अपेक्षते, तदेव च कारणमित्यपि च अङ्गीकर्तव्यम्। अतः अन्यथा पक्षधर्मिकसाध्याद्यवगाहितादेरपि प्रयोज्यता न स्यात्। अनुमितिसामान्यं प्रत्येव ज्ञानत्वादिना हेतुत्वस्य लाघवेन औचित्यात्। पक्षतादिसहकृतपरामर्शाद्युत्तरज्ञानस्य तत्प्रकाशस्यैव वा पक्षे साध्यावगाहित्वनियमात् एव अनुमित्यादेः प्रतिनियतपक्षाद्यवगाहित्वसिद्धेः। अतः प्रतिनियतपक्षाद्यवगाहित्वम् अपेक्षते चेत् किमपेक्षते? पक्षे एव हेतुमत्ताज्ञानमपेक्षते इति यथा तत्र तद्वत् प्रकृतेपि गविशक्तिज्ञानसत्त्वे एव गोविशेष्यकगोत्वप्रकारकः तत्र भानं भवितुमर्हति।
अन्यथा किं स्यात्? भवता किमुक्तं? शाब्दबोधे यो यः भासते तत्र सर्वत्र शक्तिः नापेक्षते, शक्तिप्रयुक्तत्वं नापेक्षते चेत् गौः इति पदं प्रयुक्तम्, अयं गौः इति पदं प्रयुक्तं। गोपदे प्रयुक्तेपि यथा गविशक्त्यभावेपि गोः तत्र भानं भवति, तथा घटस्यापि भानं भवतु, अथवा कस्यचित् काकस्य भानं भवतु, तत्र कुतो न भवति? भो तत्र शक्तिः नास्ति भोः, तत्र शक्तिज्ञानं न गृहीतं। गोपदस्य तत्र काके वा घटे वा मठे वा शक्तिः यस्मात् नास्ति, तस्मात् तादृशपदार्थस्य भानं न भवति इति चेत् तर्हि अवश्यं तत्र शक्तिः स्वीकर्तव्या एव। गवि तत्र अवश्यं व्यक्तौ तत्र शक्तिः स्वीकर्तव्या एव। यस्मात् गवि एव शक्तिः अस्ति गोपदस्य, घटपदस्य घटे एव शक्तिः, न तु मठे वा अन्यस्मिन् चटे वा। तस्मात् तादृशस्य उदासीनस्य तत्र भानव्यावृत्त्यर्थं, भानवारणार्थं व्यक्तो शक्तिः स्वीकर्तव्या एव, अनुमितिवदेव। किञ्च गोत्वशक्तत्वं न गोत्वसमर्थत्वं। तस्य धीरन्वय यस्य धीः अन्वयधीहेतुः अप्रसिद्धत्वात्। किञ्च गोत्वशक्तत्वं न गोत्वसमर्थत्वं। शक्तत्वं नाम गोत्वसमर्थत्वम् इति नार्थः। प्रथमदिने एव मया इदम् उपपादितं। शक्तिः नाम सामर्थ्यमिति तैः उच्यते। शक्तिः नाम पदनिष्ठसामर्थ्यं, तादृश अर्थबोधजननसामर्थ्यं, तादृश अर्थबोधजननसामर्थ्यम् इति उच्यते मीमांसकैः। अतः पदं किं भवति? समर्थं भवति, तादृशबोधजननसमर्थं भवति इति उच्यते। तर्हि गोत्वशक्तत्वं नाम न गोत्वसमर्थत्वं, तदेव निराक्रियते, मीमांसकमतं निराक्रियते। गोत्वशक्तत्वं नाम गोत्वसमर्थत्वमिति नार्थः। यस्य धीः अन्वेधीः अप्रसिद्धत्वात्। तादृशज्ञानम् अन्वेधीः प्रति कारणम् इति न प्रसिद्धं। नाम तादृशसामर्थ्यज्ञानेन कदाचिदपि अन्वयबोधः न भवति। यस्य धीः इत्युक्तौ तादृशसमर्थत्वधीः, अन्वयधीहेतुः इत्यप्रसिद्धः। अन्वयधीयं प्रति तत्कारणम् इति न सिद्धं। नापि तत् गोचरम् अभिधानात्मकम्, अभिधानामकं पदार्थान्तरम्। अभिधा इति कैश्चित् स्वीक्रियते, अभिधा इति कैश्चित् पदार्थान्तरमिति स्वीक्रियते। नापि तद्गोचरम् अभिधानामकं पदार्थान्तरं। शक्तिः नाम तादृश अभिधा इति अन्यः अतिरिक्तः पदार्थः इत्यपि न मानाभावात्। तादृश अतिरिक्तपदार्थस्वीकारे किञ्चित् प्रमाणं नास्ति। न वा गोत्वानुभवजनकत्वं। गोत्वशक्तत्वं नाम गोत्वानुभवजनकत्वं, गोत्वविषयक अनुभवजनकत्वं गोत्वशक्तत्वम् इत्यपि न। पटादिपदस्य अपि गोत्वशक्तत्वापत्तेः। तस्यापि गवादिपदाकाङ्क्षादिसाचिव्येन गोत्वानुभवजनकत्वात्। इदानीं गोपदं प्रयुक्तं, तत्र गोत्वानुभवजनकत्वं शक्तत्वम् इति उच्यते चेत् गोत्वानुभवजनकत्वं पटपदस्यापि वर्तते। गोत्वविषयक शाब्दबोधजनकत्वं कस्य अस्ति? पटस्यापि, पटपदस्यापि वर्तते। पटपदेन कथं भोः गोः तत्र शाब्दबोधः भवति इति चेत् यत्र समूहालम्बनात्मकबोधः भवति, अतः अथवा गौः पटवान्, तत्र गोः उपरि किञ्चित् वस्त्रं स्थापितं भवति, तादृशस्थले गौः पटवान् इति तत्र कश्चन बोधः जातः। पटवदभिन्नः गौः इति कश्चन शाब्दबोधः जातः। तादृशशाब्दबोधं प्रति किं तत्र कारणं? गौः पटवती अथवा वृषभश्चेत् गौः पटवान् इति तत्र तादृशवाक्यं प्रमाणं भवति। तर्हि तादृशवाक्ये पटपदमपि अस्ति, गोपदमपि अस्ति। तादृशवाक्यात् कीदृशबोधः भवति? पटवदभिन्नः अभिन्नः गौः इति तत्र बोधः जायते। तादृशशाब्दबोधजनकत्वं यथा गोपदस्य अस्ति तथा पटपदस्यापि अस्ति। गोपदसमभिव्याहृतपटपदस्य, गोपदसाचिव्येन, साचिव्येन इत्युक्तौ सहकारेण, तत् समभिव्याहृतपटपदस्यापि तादृशशब्दबोधजनकत्वमस्ति इति कृत्वा यदि केवलम् अनुभवजनकत्वं, गोत्वविषयक अनुभवजनकत्वं शक्तत्वम् इति उच्येत, गोत्वविषयक गोविषयक शब्दबोधजनकत्वं पटपदस्यापि वर्तते गोपदसहकारेण। अतः पटपदेपि गोत्वशक्त्यापत्तिः, पटपदेपि गोत्वशक्तत्वव्यवहारापत्तिः।
गृहीतं स्पष्टं वा? यत्र पटपदसहकृतगोपदं प्रयुक्तं पटपदसमभिव्याहृतगोपदं यत्र प्रयुक्तं तस्मादपि शाब्दबोधः कश्चन भवति खलु. तादृश अखण्डशाब्दबोधे तादृश अखण्डशाब्दबोधं प्रति गोपदं यथा कारणं तथा पटपदमपि तत्र कारणं भवति. शाब्दबोधः कीदृशः? गौः पटवदभिन्ना, पटाभिन्ना न भवति, गौः पटवदभिन्ना भवति. तर्हि पटवद् अभिन्ना इति यः शाब्दबोधः तादृशशाब्दबोधं प्रति गौः नाम गोपदं यथा कारणं तथा पटपदमपि तत्र कारणं भवत्येव. केवलं गौः इत्युक्तौ पटवदभिन्ना गौः इति बोधः जायते वा? अतः किं प्रयोक्तव्यं? पटवान् गौः इति प्रयोक्तव्यं. तर्हि पटपदमपि वाक्ये अपेक्षते. तर्हि एकस्मिन् वाक्ये यथा गोपदमस्ति तथा पटपदमपि वर्तते. अतः तादृशवाक्यघटकतया गोपदस्य यथा शाब्दबोधजनकत्वं, शाब्दबोधः एकः एव अस्ति, तज्जनकं पदं भिन्नं भिन्नं. रामः ग्रामं गच्छति इत्यत्र रामः गमनानुकूलकृतिमान्, ग्रामकर्मकगमनानुकूलकृतिमान् इति शाब्दबोधः जायते. तादृशशाब्दबोधजननार्थं रामपदमपि अपेक्षते, ग्रामपदमपि अपेक्षते, अं प्रत्ययः अपेक्षते, गमधातुः अपेक्षते, तिप्रत्ययः अपेक्षते. एतानि पदानि सन्ति चेदेव किं भवति? एकः अखण्डः शाब्दबोधः जायते. तादृशशाब्दबोधं प्रति यथा ग्रामपदं कारणं तथा रामपदमपि कारणम्. एवं किल? एवमेव गच्छति इत्यत्र गमधातुः अपि तादृशशाब्दबोधं प्रति कारणं. तर्हि शाब्दबोधजनकत्वं कस्य कस्य वर्तते? रामपदस्य, ग्रामपदस्य, अम्प्रत्ययस्य, सर्वेषामेव तादृशशाब्दबोधजनकत्वमस्ति. तद्वदेव पटवती गौः इत्यत्रापि, पटवान् गौः इत्यत्रापि गौः उभयलिङ्गी अस्ति, तस्मात् अहम् उभयथापि वदामि. पटवती गौः इति यदा उच्यते तर्हि पटवदभिन्ना गौः इति यः शाब्दबोधः अखण्डः, तादृशशाब्दबोधजनकत्वं गोपदस्यापि अस्ति, पटपदस्यापि अस्ति, वतुप्रत्ययस्यापि वर्तते खलु. तर्हि गोत्वविषयकशाब्दबोधजनकत्वं यथा गोपदस्य वर्तते तथा तत्समभिव्याहृतपटपदस्यापि तादृशशाब्दबोधजनकत्वम् आगतं. पटपदस्यापि तादृशशाब्दबोधजनकत्वम् आगतं. तर्हि यदि भवता शक्तत्वं नाम गोत्वविषयक अनुभवजनकत्वम् इति यदि उच्यते, गोत्वविषयक अनुभवः पटवदभिन्ना गौः इति. तादृशशाब्दबोधजनकत्वं यथा गोपदस्य तुल्यं पटपदस्यापि इति कृत्वा पटपदे गोत्वशक्तत्वव्यवहारापत्तिः. अतः शक्तत्वं नाम अनुभवजनकत्वं बोधजनकत्वमिति न वक्तव्यम्. न वा गोत्वानुभवजनकत्वं पटादिपदस्यापि गोत्वशक्तत्वापत्तेः, पटादिपदस्यापि गोत्वशक्तत्वापत्तेः. कुतः? तस्यापि गवादिपदाकाङ्क्षादिसाचिव्येन गोत्वानुभवजनकत्वात्. न च गोत्वानुभवसामान्यं प्रति हेतुत्वं तथा गोत्वानुभवसामान्यं प्रति हेतुत्वं गोपदशक्यत्वम् इति उच्यते चेत् इत्यपि न. कुतः? गवादिपदेपि असत्वात्. गवादिपदेपि गोत्वानुभवसामान्यं प्रति कारणत्वं नास्ति. गोत्वानुभवसामान्यं प्रति गोपदं तत्र कारणं न भवति. नापि गोत्वानुभवजनकत्वप्रकारक नित्यसङ्केतवत्वं, तादृशसङ्केतवत्वमात्रं वा गोत्वशक्तत्वम् इति साम्प्रतम्. गोत्वशक्तत्वं नाम गोत्वानुभवजनकत्वप्रकारक नित्यसङ्केतवत्वं. सङ्केतः नाम ईश्वरेच्छा. तादृश ईश्वरेच्छायां प्रकारतया किं भासते? गोत्वानुभवजनकत्वं. गोत्वानुभवजनकत्वं तत्र भासते. विशेष्यविधया इदं प्रकारविधया गोत्वानुभवजनकत्वं भासते. तादृशगोत्वानुभवजनकत्वप्रकारकनित्यसङ्केतवत्वं शक्तत्वम् इत्यपि न वक्तव्यं. गोपदं विशेष्यविधया भासते. गोपदं गोत्वानुभवजनकं, गोपदं गोत्वानुभवजनकम् इति ईश्वरेच्छा. गोपदं गोत्वबोधकं भवतु इति खलु ईश्वरस्य इच्छायाः आकारः. तर्हि गोत्वानुभवजनकत्वप्रकारक गोपदविशेष्यक नित्यसङ्केतवत्वं गोपदे विद्यमानशक्तत्वम् इत्यपि न वक्तव्यम्. कुतः? गोपदं गोत्वेन गवानुभवस्य जनकतया
न संकेतितम् इत्यादिग्रहेऽपि तस्य ग्रहात् गोत्वेन गोः अन्वयधी प्रसङ्गात् इति एवं रीत्या उच्यते चेत् गोपदं गोत्वेन गवानुभवस्य जनकतया न संकेतितम् इति एकं ज्ञानं स्वीकृतं, निषेधात्मकं ज्ञानं स्वीकृतं। तत्र नै भासते, नयर्थः भासते। गोपदं गोत्वेन गवानुभवस्य जनकतया न संकेतितम् इति ग्रहः भवति चेदपि शब्दबोधः स्यात्। कुतः? तत्र एते सर्वमपि विषयः अस्ति। नाम गोत्वानुभवजनकत्वं तत्र विषयः वा न वा ज्ञाने? विषयः भवति। तदभावः विषयश्चेत् तत् प्रतियोगितया इदं विषयः तत्र भवत्येव। अभावज्ञाने प्रतियोगी अपि तत्र विषयः भवत्येव इति कृत्वा तद्विषयकग्रहादपि गोत्वेन गोः तत्र अन्वयधी प्रसङ्गात् गोत्वेन गोविषयकज्ञानापत्तिः। किन्तु सिद्धान्तः उच्यते गोत्वेन गवानुभवस्य जनकतया संकेतितत्वं तथा। किं शक्तत्वं नाम गोत्वेन गवानुभव जनकतया संकेतितत्वं। गोत्वेन गवानुभवस्य जनकतया संकेतितत्वमेव गोपदे विद्यमानशक्तत्वं। तथा च पदधर्मिक तज्ज्ञानत्वेन गोत्वप्रकारकशाब्दं प्रति हेतुतायां गोत्वस्य इव तद्विशिष्टस्य गोरपि विषयविधया अवच्छेदकत्वात् अवश्यं गोत्वादिविशिष्ट गवादिः गवादिपदस्य अर्थः। एवञ्च शक्तत्वं नाम किम् अस्माभिः व्यवस्थापितं? गोत्वेन गवानुभवस्य जनकतया संकेतितत्वम् इति उक्तं। तर्हि गोत्वस्य यथा भानार्थं गोत्वेन गवानुभवस्य संकेतितत्वम् अपेक्षते, जनकतया संकेतितत्वं ज्ञानमपेक्षते, तद्वदेव पदधर्मिक तज्ज्ञानत्वेन गोत्वज्ञानत्वेन गोत्वप्रकारकशाब्दं प्रति हेतुतायां गोत्वस्य यथा कारणत्वं गोत्वस्य इव तद्विशिष्टस्य गोः विषयविधया अवच्छेदकत्वात्। तत्र गोत्वं यथा अवच्छेदकं भवति पूर्वं मया वर्णितं। तादृशशब्दबोधनिष्ठ जन्यतानिरूपित जनकता शक्तिज्ञाने, तादृशशक्तिज्ञाने विषयविधया विषयतासम्बन्धेन किं भासते? गोत्वं भासते। गोत्वं जनकतावच्छेदकं भवति विषयतासम्बन्धेन। यथा विषयतासम्बन्धेन गोत्वं जनकतावच्छेदकं तथा विषयतया गौः अपि तत्र जनकतावच्छेदिका भवति। गौः अपि तत्र जनकतावच्छेदिका भवति। गोत्वस्य इव तद्विशिष्टगोः अपि विषयविधया अवच्छेदकत्वात्, विषयविधया अवच्छेदकत्वात् अवश्यं गोत्वादिविशिष्टः गवादिः गवादिपदस्य अर्थः। अतः गोपदस्य कः अर्थः? गोत्वविशिष्टगौः, गोत्वादिविशिष्टः गवादयः गोपदस्य अर्थः। गोपदस्य गोत्वविशिष्टगविशक्तिः इति सिद्धान्तः व्यवस्थापितः। एवञ्च केवल गोत्वे शक्तिग्रहेण गोविशेष्यकगोत्वप्रकारकशब्दबोधः न कदाचिदपि भवितुमर्हति इति कृत्वा गवि अपि शक्तिः अवश्यं स्वीकर्तव्या, गोः अपि जनकतावच्छेदककोक्षो प्रवेशः अवश्यं कर्तव्यः। तेन च शाब्दबोधे गोः तत्र विशेषविधया भानम् उपपादयितुं शक्यते, नान्यथा इति प्राभाकरमतं निराकृत्य स्वसिद्धान्तः उपस्थापितः। नास्ति यतोहि गोत्वेन तस्य अनुगमः यस्मात् क्रियते तस्मात् आनन्त्यं परिह्रियते नैयायिकेन। जनकतावच्छेदक आनन्त्यम् आपादितं। कदा आनन्त्यं स्यादिति चेत् गोः यदि स्वरूपतः भानं केवल गौरेव तत्र भासते चेत् गोत्वेन रूपेण निखिलगवां तत्र ज्ञानं तु भवितुमर्हति। गोत्वेन रूपेण तत्र निखिलगवां तत्र ज्ञानं भवितुमर्हति इति एकम्। अन्यच्च जनकतावच्छेदकं किं भवति? गौः जनकतावच्छेदकः भवति गौः। जनकतावच्छेदकता कुत्र? गवि। यदि गावः अनन्ताः तत्र सर्वत्र जनकतावच्छेदकत्वं कल्पनीयमिति कृत्वा आनन्त्यम् आपादनीयं। परन्तु जनकतावच्छेदकतात्वेन रूपेण जनकतावच्छेदकतायाः अनुगमः क्रियते। निखिलगोषु विद्यमाना या जनकतावच्छेदकता तस्याः जनकतावच्छेदकतायाः जनकतावच्छेदकतात्वेन रूपेण अनुगमः क्रियते। यदा अनुगमः क्रियते तदा
व्यक्तेः अनन्त्यम् अस्ति इति कृत्वैव तत्र अनुगमः क्रियते। अनुगमेन किं भवति? ज्ञाने सौकर्यं। नाम अनन्त्यं भवति इति कृत्वा एकः एव घटः अस्ति जगति तले इति स्वीकर्तुं शक्यते वा? अनन्तघटस्वीकारे गौरवं भवति। अतः जगतीतले कति घटाः सन्ति? एकः एव घटः अस्ति, लाघवम् इति। तथा अप्रामाणिकलाघवं किञ्चित् सम्पाद्य प्रयोजनं नास्ति। यद् लाघवं सम्पाद्यते तत् प्रामाणिकम् अपेक्षते। परन्तु तादृश सर्वेषां घटानां ज्ञानं यदि कारणमिति उच्यते, सर्वेषां घटानां यदि ज्ञानं सम्पादनीयं चेत् बहु क्लिष्टम्। आजीवनं सः न्यायशास्त्रारम्भात् पूर्वं किं कुर्यात्? घटं यत्र यत्र घटः अस्ति सर्वत्र दृष्ट्वा आगच्छति। तावता यदा इतः आरभ्यते, शृङ्गेरितः सः आरभते घटं द्रष्टुं, काश्मीरपर्यन्तं यदा गच्छति तावता शृङ्गेरिमध्ये नूतनाः घटाः उत्पन्नाः भवन्ति पुनः। तावता इति असर्वज्ञदुर्ज्ञेयत्वं तु अस्ति एव। परन्तु घटत्वेन रूपेण तस्य सामान्यलक्षणाप्रत्यासत्य निखिलघटानां एतद्देशस्थानां देशान्तरस्थानां निखिलघटानां घटत्वेन रूपेण अनुगमय्य निखिलघटानां ज्ञानं यथा सम्भवति, तथा घटे विद्यमानाया जनकतावच्छेदकता तादृश अनन्तजनकतावच्छेदकतानामपि जनकतावच्छेदकतात्वेन अनुगमं कृत्वा जनकतावच्छेदकतात्वं तत्र किं भवति? सामान्यलक्षणा। तादृशसामान्यलक्षणाप्रत्यासत्य जनकतावच्छेदकतात्वेन जनकतावच्छेदकतायाः तत्र ज्ञानं सम्भवति। तादृशजनकतावच्छेदकीभूतगोः तत्र ज्ञानेन शक्तिग्रहः उपपादयितुं शक्यते। नैयायिकमते सर्वविधरोगस्य कृते मेडिसिन् अस्ति, अतः सर्वमपि तत्र उपपादयितुं शक्यते, क्लेशः नास्ति। अतः व्यक्तौ शक्तिस्वीकारे आनन्त्यं चेत् वयम् अनुगमं कुर्मः। नैयायिकाः अनुगमं कर्तुमेव उपविष्टाः सन्ति। अतः तादृश अवच्छेदकतात्वेन रूपेण अनुगमय्य ज्ञानं सुकरं भवितुमर्हति। तादृशज्ञानस्य कारणत्वमपि उपपादयितुं शक्यते। इत्येतावता प्रातःकालीनसत्रं समापयामः।